मम अनुकोण्य धर्मपत्नी धर्मपत्न्याः ब्रह्मण्ये नामधेयवत्याः सह कुटुम्बस्याः भारद्वाजगोत्रोद्भवस्य कृष्णमूर्तिधर्मनामधेयस्य धर्मपत्नी धर्मपत्न्याः आदिलक्ष्मीनामधेयवत्याः सह कुटुम्बस्याः हर्तसुगोत्रोद्भवस्य हर्तप्रसादधर्मनामधेयस्य धर्मपत्नी धर्मपत्न्याः गिरिजानामधेयवत्याः सह कुटुम्बस्य अस्य यजमानस्य नीरुकुलगोत्रोद्भवस्य मोहन नामधेयस्य धर्मपत्नी धर्मपत्न्याः अनुपमा नामधेयवत्याः सह कुटुम्बस्य सर्वेषां यजमानानां भक्तजनानां सह कुटुम्बानां क्षेमस्थैर्यधैर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विध फलपुरुषार्थसिद्ध्यर्थं त्रयस्त्रिंशत्कोटिदेवता पूजा फलप्राप्त्यर्थं यथया यथाधिक्यसम्भवद्भ्यद्रव्यैः सम्भवद्भ्यत्पदार्थैः कुम्भविदानेन कुम्भविदाप्रकारेण यावच्छक्ति ध्यान आवधि त्रयस्त्रिंशत्कोटिदेवता स्वरूपात्मक गोविधनदेवता त्रयस्त्रिंशत्कोटिदेवता स्वरूपात्मक गोविधनदेवता प्रीत्यर्थं यावच्छक्ति ध्यान आवाहनादि षोडशोपचार पूजां करिष्ये पदंग कलशाराधनं करिष्ये कलशगन्धपुष्पाक्षतैः अभ्यच्च कलशस्य मुखे विष्णुं कण्ठे प्रथमः भूते तत्त्वस्थितो ब्रह्ममध्ये मातृजाः विश्वोपसागराः सर्वे सप्तद्वीपावसुन्धराः ऋग्वेदो यजुर्वेदः सामवेदो ब्रह्मणः अंगैश्चदहिताः सर्वे कलशान्तसमाश्रिताः गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरी जलेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी च विख्याताः पञ्चगङ्गा त्रिवेणिताः आयान्तु श्री गोविन्ददेवता पूजार्थं मम अनुकोटिदुरितक्षयकारकाः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवीं आत्मानं च सम्प्रोक्ष्य ओम नमो गोभ्यः श्रीमतीभ्यः सौरभेयीभ्यः एव च नमो ब्रह्मदूताभ्यश्च पवित्राभ्यो नमो नमः गवामङ्गेषु तिष्ठन्ति भुवनानि चतुर्दश यस्मात् तस्मात् शिवं मे स्यादिह लोके परत्र च गोमात्रे नमः ध्यायामि ओम आगच्छ देवी कल्याणी शुभां पूजां गृहाण च वत्सेन सहितां पाहं देवीमावाहयाम्यहं गोमात्रे नमः आवाहयामि नानारत्नसमायुक्तं कार्तस्वरविभूषितम् आसनं ते मया दत्तं गृहाण जगदम्बिके गोमात्रे नमः नवरत्नखचितदिव्यसिंहासनं समर्पयामि सौरभेयी सर्वहिते पवित्रे पापनाशिनी गृह्णीष्मैतन्मया दत्तं पाद्यं त्रैलोक्यवन्दिते गोमात्रे नमः पादयोः पाद्यं समर्पयामि सर्वदेवमये देवी सर्वतीर्थमये शुभे गृहाणार्घ्यं मया दत्तं सौरभेयी नमोऽस्तुते गोमात्रे नमः हस्तयोः अर्घ्यं समर्पयामि देहस्थितासि रुद्राणि शङ्करस्य सदा प्रिया धेनुरूपेण सा देवी मम पापं व्यपोहतु गोमात्रे नमः मुखे आचमनीयं समर्पयामि या लक्ष्मीः सर्वलोकेषु या च देवेष्वस्थिता धेनुरूपेण सा देवी मम पापं व्यपोहतु गोमात्रे नमः शुद्धोदकस्नानं समर्पयामि आच्छादनंगमेवद्यां सम्यक् शुद्धं सुशोभनं सुरभिर्वस्त्रदानेन प्रियतां परमेश्वरी गोमात्रे नमः वस्त्रार्थं पुष्पाक्षतां समर्पयामि सर्वदेवमये देवी चन्दनं चन्द्रसन्निभं कस्तूरी कुङ्कुमाख्यं च सुगन्धिं प्रतिगृह्यतां पशुकुङ्कुमं गोमात्रे नमः हरिद्राचूर्ण कुङ्कुमविलेपनं समर्पयामि तुलसी कुंभमन्दार पारिजाता भूतैर्युतां वनमालां प्रदास्यामि गृहाण जगदीश्वरी गोमात्रे नमः पुष्पाणि पूजयामि अथ गोरङ्गेषु सर्वान् देवान् आवाहयामि शृङ्गमूलयोः ब्रह्मविष्णुः आवाहयामि शृङ्गाग्रयोः सर्वतीर्थान्यावाहयामि ललाटे महादेवमावाहयामि ललाटाग्रे महादेवमावाहयामि नासवंसे शङ्मुखमावाहयामि कर्णयोरश्विनावाहयामि चक्षुषोः शशिभास्करावाहयामि जिह्वायां वरुणमावाहयामि हुङ्कारे सरस्वतीमावाहयामि गण्डयोर्मध्ये धर्ममावाहयामि ओष्ठयोः सन्ध्याद्वयमावाहयामि ग्रीवायां इन्द्रमां बुद्धिदायीनां
समृद्धिं महवं धनधान्य विवर्धिन्यै महवं यशोदायै महवं सुयशः पूर्णायै महवं यशोदानन्दवर्धिन्यै महवं धर्मज्ञायै महवं धर्मविभवायै महवं धर्मरूपतनुरुहायै महवं विष्णुपादोद्भवे प्रख्यातायै महवं वैष्णव्यै महवं विष्णुरूपिण्यै महवं वसिष्ठपूजितायै महवं शिष्टायै महवं कान्तायै महवं कान्ताय शुभकर्यै महवं सुरूपायै महवं बहुरूपायै महवं अच्छायै महवं कर्पूरायै महवं कपिलायै महवं अमलायै महवं साधुशीलायै महवं साधुरूपायै महवं साधुवृन्दनिषेवितायै महवं सर्ववेदमय्यै महवं सर्वदेवरूपायै महवं प्रभावत्यै महवं वसुनानुहित्रे महवं रुद्रमात्रे महवं मातृमहोदर्यै महवं तुष्ट्यै महवं पुष्ट्यै महवं स्वधायै महवं मेधायै महवं दुर्ध्यै महवं सिद्ध्यै महवं स्मृत्यै महवं धृत्यै महवं कान्त्यै महवं लक्ष्म्यै महवं महामायायै महवं महादेवादिवन्दितायै महवं तेजस्वरूपायै महवं देवेत्यै महवं लोकानामलहारिण्यै महवं जाह्नव्यै महवं यमुनायै महवं गोदायै महवं सूर्यपुत्र्यै महवं सरस्वत्यै महवं योगानन्दायै महवं योगसिद्धिप्रदायै महवं योगिनीसेवितायै महवं श्रीकर्यै महवं श्रीमत्यै महवं श्रीदायै महवं श्रीमद्गोलोकवल्लभायै महवं गोमात्रे महवं त्रयस्त्रिंशत्कोटिदेवतास्वरूपात्मकगोविधदेवतायै महानानाविधपरिमलपत्रपुष्पाक्षरपूजां समर्पयामि धूपं वनस्पत्युद्भवे धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि उदयं ब्रह्मस्वरूपं सूर्योऽयं ब्रह्मस्वरूपं महेश्वरं सायंकाले स्वयं विष्णुस्त्रिमूर्तिस्तु दिवाकरः श्रीगोमात्रे नमः साक्षात् प्रत्यक्ष जगज्योतिं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि ताम्बूलचर्वणानन्तरं शुद्ध आचमनीयं समर्पयामि ओम हिरण्यपात्रं मधो पूर्णं వెనక్కి వెళ్ళి చూడండి हिरण्यपात्रं मधो पूर्णं ददाति मधव्योधानीति एकधा ब्रह्मणं वहति एकधैव यजमानः ददाति गोमात्रे नमः कर्पूर आनन्दमङ्गलनीराजं दर्शयामि नीराजनानन्तरं शुद्ध आत्मनीयं समर्पयामि नमस्करोमि नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः।
गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः श्रीधराय नमः श्रीकेशाय नमः पद्मनाभाय नमः दामोदराय नमः कृष्णाय नमः वासुदेवाय नमः नृसिंहाय नमः निरुद्धाय नमः अथोषदाय नमः नारायणाय नमः अच्युताय नमः तिष्ठन्तु भद्रदाय समारभे ఇక్కడ అందరం కలిసి చదువుదాం అనుకున్నాం కదా విష్ణు సహస్రం. అందరం కలిసి చదవడం ప్రారంభిద్దాం. దాన్ని అక్షరంగా స్వీకరించి అక్షరంలో పువ్వులతో కూర్చి విష్ణు సహస్రం పారాయణాన్ని సంకల్పం చేయకపోతే పూర్వోత్తర పీఠిక అక్కర్లేదు. కాబట్టి క్షీరోదన్వత్ప్రదేశే తెచ్చి చదవండి. క్షీరోదన్వత్ప్రదేశే శుచిమణి విలసత్సైకటే మౌక్తికానాం मालाकृतासनस्तस्फटिकमणिभै मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरतभ्रैरुदैरजितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयात् कलिनगदा शङ्खवाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्विरसुरविरश्चन्द्रसूर्यौ च नेत्रे कर्णावासासिरोद्यौः भवविदहनो यस्य वास्तेयमप्तिः अन्तस्तं यस्य विश्वं सुरनरधरो भोगि गन्धर्वदैत्यैः चित्रं नम्रं यदेतं त्रिभुवनबहुशं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योनिहृद्यानगम्यं वन्दे विष्णुम् अवभयहरं सर्वलोकैकनाथं सशंसचक्रं सकिरीटकुण्डलं सबीतवस्त्रं सरसीरुवेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोत्सासिताङ्गं पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं हरिः ओम्
विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतमुद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वस्यर्वशिवस्तानुद्भूताभिर्निधिरव्ययः सम्भवो भावनो भक्ता प्रभुरीश्वरः स्वयंभूशम्भुरादित्यः पुष्कराक्षो महास्मनः अनाभिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो नरप्रभुः विश्वकर्मा मनुस्त्रस्ता स्तविष्ठस्तविरो ध्रुवः अग्राह्यस्यास्वतः कृष्णो लोहिताक्षप्रदग्धनः प्रभूतस्त्रिकबुद्धामा पवित्रं मङ्गलं परम् ईशानः प्राणः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतघ्न कृतिरात्मवान् सुरेशशरणं शर्मा विश्वदेवा प्रजाभवः अहः संवत्सरो व्याहः प्रत्ययः सर्वदर्शनः अयः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः पुरुषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनासत्यः समात्मा संहितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो कौशिकः नाभः पवनः पावनो नरः कामः कामकृत्कान्ता कामः कामप्रदः प्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपस्य सहस्रविधान्तदिः इष्टो विशिष्टशिश्रेष्ठस्तिखण्डीनहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणयो वासवानुजः अपानिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्धः स्कन्धधरो दुर्यो बलतो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः परञ्जयः अशोकस्तारणः शूरः सौरिध्यमीश्वरः अनुकूलस्य पावर्ती पत्नी पद्मविभीषणः पद्मनाभो अरविन्दाक्षः पद्मगर्भस्य वीरवृत् महद्विरुद्धो रुद्धात्मा महाश्चो गरुडध्वजो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानङ्कारणङ्कपालिकत्तारः व्यवसायो व्यवस्थानः संस्थानस्तानभोक्तृवः हरद्विपदोत्तमम् सुहृदः सुमुखः सूक्ष्मः सुरोषः सुखदः सुहृत् मनोहरो वितक्रोधो वीरबाहुर्विदारणः स्वामनः स्वरसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सीरत्नगर्भो धर्मकृत् धर्मकृत् धर्मी सरसत्सरमक्षरम्
मनोदवृत्तित्यदुष्यं मन्ममन्नादयेव च आत्मयोगी स्वयं ज्ञातो वैधानः सामरायणः केवलीनन्दनस्रष्टाचिरीशः पापनाशनः शङ्खभृन्नन्दरीजगद्गुरुः व्योमदेशो महासेनजनकश्चारुविक्रमः रुद्रो भूतपतिस्तानुर्बहिर्भूत्रियोगिकम्बरः हस्तमूर्तिरनेकात्मा शाश्वतः शुभ्रविग्रहः शाश्वतखण्डवरसुभूतयःपाशविमोचकः गृहः पशुपतिर्देवो महादेवो निरो हरिहरेश्वरी భూషాలలో కూర్చొని విష్ణు సహస్రం చదవడం అంటే మహాప్రీతి మహానుభావుడైన సంకల్పంతో ఈ మఠాన్ని ఏర్పాటు చేశారు. ఒక్కసారి అద్వైత గురు పరంపర అందరికీ నమస్కారం చేద్దాం. శృతి స్మృతి పురాణానాం ఆలయం కరుణాలయం నమామి భగవత్పాద శంకరం లోకశంకరం సదాశివ సమారంభాం శంకరాచార్య మధ్యమాం అస్మదాచార్య పర్యంతాం వందే గురు పరంపరాం. Deus